नमः संस्कृताय प्रियमित्राणि। केन्द्रीयसंस्कृतविश्वविद्यालयस्य विभिन्नेषु परिसरेषु एषः श्रीसदाशिवपरिसरः पुर्यां विद्यमानः। अस्मिन् परिसरे संस्कृतप्रियाः बहवः छात्राः अध्ययनं कुर्वन्ति। अस्मिन् परिसरे छात्राणाम् अध्ययनार्थं सुव्यवस्थितः शैक्षणिकभवनं निर्मितम् अस्ति। अत्र प्राक्शास्त्रीकक्षातः आरभ्य विद्यावारिधिपर्यन्तम् आहत्य 200 छात्राः अध्ययनं कुर्वन्ति। पूजार्चनार्थं भगवती सरस्वत्याः वाणीमन्दिरं नाम्ना एकं मन्दिरम् अस्ति। छात्रान् पाठयितुं सुदक्षाः अध्यापकाः नियोजिताः आसन्। छात्राणां सर्वस्मिन् विषये ज्ञानवर्धनार्थम् उच्चकोटिरं पुस्तकं युक्तपुस्तकालयः अपि अस्ति। अस्मिन् परिसरे छात्राः न केवलं शैक्षणिकक्षेत्रे अपि तु क्रीडाक्षेत्रे, सांस्कृतिकक्षेत्रे एवं प्रकारेण विभिन्नक्षेत्रे सुदक्षाः सन्ति। छात्राणां क्रीडार्थे क्रीडाप्रान्तरम् अस्ति। सांस्कृतिककार्यं समापनार्थम् एकं विशालसभागारम् अस्ति। पुनः पाठनार्थे आगताः छात्राणां कृते एकः बालिकाछात्रावासः एकः बालकछात्रावासश्च अस्ति। छात्राणाम् उत्साहवर्धनार्थे विभिन्नानि कार्यक्रमाणि आयोज्यते, यथा युवमहोत्सवः, रूपकमहोत्सवः भवन्ति। अध्ययनरताः छात्राणां कृते छात्रवृत्तिः अपि प्रदीयते। अत्र विभिन्नानि शास्त्राणि अधिकृत्य पठनपाठनं व्यवस्था प्रचलति। एवं प्रकारेण अनेकानि विभागानि सन्ति, यथा आधुनिकविभागः, पुराण इतिहासविद्याशाखा, संस्कृतसाहित्यविद्याशाखा, न्यायविद्याशाखा, धर्मशास्त्रविद्याशाखा, क्रीडाविभागाः सन्ति। शास्त्राणां रक्षार्थे अस्य परिसरस्य महत् योगदानम् अस्ति। मम कृते मम विश्वविद्यालयः केवलम् अध्ययनस्थानं नास्ति, किन्तु सा एषा स्थली यत्र स्वप्नानि आकारं लभन्ते, यथा च भविष्यं निर्मीयते। अतः अहं गर्वेण वदामि, सदाशिवोऽयं चिरवन्दनीयः।